सर्वैश्वर्यप्रदायिन्यै नमः ऐं ह्रीं श्रीं सर्वज्ञानमय्यै नमः ऐं ह्रीं श्रीं सर्वव्याधिविनाशिन्यै नमः ऐं ह्रीं श्रीं सर्वाधारस्वरूपायै नमः ऐं ह्रीं श्रीं सर्वपापहरायै नमः ऐं ह्रीं श्रीं सर्वानन्दमय्यै नमः ऐं ह्रीं श्रीं सर्वरक्षास्वरूपिण्यै नमः ऐं ह्रीं श्रीं सर्वेप्सिलभप्रदायै नमः ऐं ह्रीं श्रीं सर्वरक्षाकरचक्रस्वामिन्यै नमः ऐं ह्रीं श्रीं निर्भययोगिन्यै नमः ऐं ह्रीं श्रीं वसिन्यै नमः ऐं ह्रीं श्रीं कामेश्वर्यै नमः ऐं ह्रीं श्रीं मोदिन्यै नमः ऐं ह्रीं श्रीं विमलायै नमः ऐं ह्रीं श्रीं अरुणायै नमः